कृष्णं वंदे जगद्गुरुं। अद्य अर्वाचीन ज्योतिर्विज्ञाने दशम पत्रे ग्रहणम अवलंब्य किंचित वच्मि। ग्रहणस्य पाठ्यक्रमे निर्धारणं वर्तते तर्हि किमुद्देश्यमस्य। अत्र वस्तुतः ग्रहणस्य ज्ञानं सौविध्येन भवति इत्येकः पक्षः। ग्रहणानां भेदस्य ज्ञानेति नैपुण्यं मायाति। भूभायाः मानसाधने सामर्थ्यं वर्धते। ग्रहणस्य संभवासंभवज्ञानं निश्चितरूपेण जायते। अन्येषां ग्रहाणामपि छायासाधने प्रावीण्यं मायाति। एवमेव आकाशीयघटनानां चमत्काराणां च यथार्थत्वेन ज्ञानं भवति। ग्रहधातु ल्युटि इति कारणेन अनादेशे तस्य अणत्वे ग्रहणपदं निष्पद्यते। वस्तुतः ग्रहणशब्देन खगोलीय घटना विशेषस्य बोधो भवति। यत्र चंद्रस्य सूर्यस्यापि छादनं जायते। कथं न भवति सर्वदा ग्रहणं। कथं पूर्णिमायां प्रतिपूर्णिमान्ते चंद्रग्रहणं न भवति। कथं प्रति अमान्ते सूर्यग्रहणं न भवति। ग्रहणस्य प्रयोगे प्रकाशस्य के कीदृशाः नियमाः प्रयुज्यन्ते। प्रकाशस्य किरणः जतः सर्वदा सरलरेखायां गच्छन्ति अतेव प्रकाशानुरोधेन अपरभागे पदार्थस्य छाया केन रूपेण समुत्पद्यते। एवमेव ग्रहणसम्बन्धे विभिन्न प्रकाराः विभिन्न नियमाश्च सन्ति। प्राचीन करणग्रन्थेभ्यः साधिताः ग्रहाः अधुना द्विगणितैक्यं न प्राप्नुवन्ति। अतः येन गणितीयविधानेन द्विगणितैक्यं भवेत् ग्रहणादीनां सूक्ष्मत्वेन साधनं भवेत् एतदर्थम् अर्वाचीन ज्योतिर्विज्ञानस्य मूलमनुसृत्य अस्मिन् पाठ्यक्रमे किञ्चित् निरूप्यते विविच्यते। तत्र अस्ति कि वस्तुतः अस्मा भारतीय सिद्धान्तेष्वपि भूः तदूर्ध्वं भूगोलीयान्तरिक्षं तदूर्ध्वं ग्रहमण्डलं सूर्यश्च तदूर्ध्वं नक्षत्रमण्डलं नक्षत्रमण्डलं। परन्तु ग्रहणसाधने नक्षत्रादीनां विचारः न क्रियते। अत्र केवलं छाद्यः छादकश्च मुख्यत्वेन विचार्यते। तत्र चंद्रग्रहणे चंद्रः छाद्यः भूभा छादिका, सूर्यग्रहणे सूर्यश्छाद्यः चंद्रभा छादिका भवति। अतएव चंद्रग्रहणे या भूभा भवति तस्याः राहोः इति नामकरणं दृश्यते। प्रायः वैदिकवाङ्मये पुराणेष्वपि राहुकृतग्रहणम् इति सर्वत्र प्रयोगः प्राप्यते। परन्तु राहु नामकः कश्चिद् असुरविशेषः। परन्तु वस्तुगत्या कश्चिद् असुरः छादको न भवति। कश्चिद् असुरः छादको न भवति तर्हि कथं प्राचीनैः असुरकृतछादनं निरूपितम्? तत्र अमरकोशप्रमाणेन ज्ञायते यत् राहोः एका संज्ञा वा एकं नामान्तरम् असुर इत्यपि विद्यते, तम इत्यपि विद्यते। अतः राहुशब्दः वस्तुतः तमस्यैव वाचकोऽस्ति। राहुशब्दः तम इत्यस्य वाचकोऽस्ति। अतः अन्धकारः वा अन्धकारेण यत् छादनं भवति तदेव वैदिकवाङ्मये पौराणिकवाङ्मयेऽपि राहुकृतछादनम् असुरकृतछादनम् इति कथ्यते। भास्करेण स्वकीये ग्रन्थे सिद्धान्तशिरोमणौ पौराणिकमतेन समन्वयार्थं वस्तुतः विशिष्टमार्गः प्रदर्शितः। तेन कथितं कि राहुकुमण्डलगः शशाङ्कः
शशाकगस्थादयते न बिंबम तमोमय शंभुवर प्रसादात् सर्वांगनानां विरुद्ध अविरुद्धमेतत् दिग्देश कालाभरणादि भेदैः न बाधको राहुरिति ब्रुवन्ति जन्मानिनः केवलगोल विज्ञा सर्वांगनानां विरुद्धमेतत् इति भास्करीय प्रमाणं वस्तुतः ध्येयं वर्तते। वस्तुतः यत् पौराणिक ग्रंथे राहु कृत ग्रहणं निरूपितं तत्र कारणं विद्यते कि राहु नामकः असुर विशेषः पर्वकाले चंद्रच्छायायां भूच्छायायां च विशति इति ब्रह्म वरानुरोधेन ब्रह्मणः वरप्रसादानुरोधेन राहु कृत ग्रहण कथने नास्ति दोषः तथा इत्यनेन गोलीय सिद्धांते नापि अभेद एव जायते। असुर शब्दः न सुरः असुरः पूर्व सुर देवाः सुरद्विषाः ये पूर्वकाले देवाः आसन् दीप्तयुक्ताः आसन् परवर्ती काले दीप्तिं विहाय यदा अन्यथा तमादिभिः आवृताः भवन्ति ते असुरत्वेन ख्याताः। राहुः स्वरूपमपि तादृशमेव अस्ति अस्माकं सौरमण्डले। यद्यपि सामान्य रूपेण राहुः केतोश्च कश्चित् गोलः पिण्डो वा नास्ति खगोले। राहुः केतोः कश्चित् खगोलीय पिण्डः आकाशे नास्ति। तत्र भवति किं कि वस्तुतः चन्द्रमार्ग क्रांतिमण्डलयोः विमण्डल क्रांतिमण्डलयोः प्रथम सम्पातः राहुरिति द्वितीय सम्पातः केतुरिति प्रायः पातासन्ने सम्पातस्थानासन्ने सम्पाते वा ग्रहणं भवति। अतएव तस्य राहु संज्ञा कृता अयम् अस्य समाधानात्मकः पक्षः विद्यते। तर्हि केन रूपेण ग्रहणं जायते कदा ग्रहणं भवति कदा ग्रहणं संभवति कथं प्रतिपूर्णिमान्ते अमान्ते वा चन्द्रग्रहणं सूर्यग्रहणं वा न जायते तथा यदा ग्रहणं भवति तस्य चक्रनिर्माणं केन रूपेण क्रियते एवमेव ग्रहणे प्रयुक्त प्रकाशस्य के नियमाः सन्ति प्रकाशस्य सदा सर्वदा सरलरेखायां गमनं भवति। तर्हि यदि कश्चित् गोलः पिण्डो वा भौतिकपदार्थो वा यदि अवरोधको भवेत् तर्हि निश्चितरूपेण अपरदिशि अंधकार एव तिष्ठति एवमेव भूगोलेऽपि जायते। भूगोलस्य एकस्मिन् भागे सूर्यस्य प्रकाशः पतति परन्तु द्वितीय भागे किं भवति द्वितीय भागे भूच्छाया निस्सरति। यदा भूच्छायायां चन्द्रः विशति तदा चन्द्रग्रहणं जायते परन्तु प्रतिपूर्णिमान्ते तथा न भवति अर्थात् छाया चन्द्रात् ऊर्ध्वभागात् अधःभागात् दक्षिणभागात् वामभागात् वा निस्सरति। फलतः यदा छायायां चन्द्रः नायाति तदा चन्द्रग्रहणं न जायते। कदा भवति एतादृशी स्थिति तत्र कथितं भानोः भार्धि महिच्छाया तत्तुल्यैर्क समेऽपि वा शशाङ्कपाते ग्रहणं कियद् भागाधिकोनके इति सौरोक्तप्रमाणेन निरूपितं कि सूर्यश्चन्द्र यदा सूर्यः चन्द्रच्छायया आवृतो भवति तदा सूर्यग्रहणं यदा चन्द्रः भूभया आवृतो भवति तदा चन्द्रग्रहणं जायते। तत्र ग्रहणे पातासन्ने माणिक्यार्धादर्पेसरे ग्रहणं संभवति सर्वदा माणिक्यार्धादर्पसरस्य उपलब्धिर्न भवति अतएव प्रतिपूर्णिमान्ते चन्द्रग्रहणं तथा प्रति अमान्ते सूर्यग्रहणं न जायते। वस्तुतः अमायां सूर्यचन्द्रयोः राश्यादि प्रमाणं तुल्यं भवति। अतः अधः कक्षा स्थितः चन्द्रः यदा तस्माद् अधः भागे पृथ्वी भवति तो अधः कक्षायां चन्द्रो भवति तो चन्द्रच्छाया भूगोलस्य जस्मिन् पृष्ठे पतति तो छायान्तरवर्तिनः सूर्यग्रहणं पश्यन्ति। एवमेव यदा चन्द्रः भूभायां विशति तो भूभायां विशति तदा किं भवति प्रायः
भूगोलस्य एकस्मिन् भागे भूगोलस्य वे छाया भवति सा छाया चंद्र कक्षा मतित्य बहिर्जाति जदा चंद्र जदा भूच्छायायां चंद्र विशते तदा किं भवति तस्मिन् छायाक्षारित भूप्रदेशे छायाक्षारित भूप्रदेशे यथा यथा चंद्र भुवायां विशति तथा तथा अंधकारेण तमसा आवृतो भवति तथा पृथिव्याः वासिनः चंद्रग्रहणं पश्यन्ति इयम् अस्ति गोलीया स्थिति अस्य विशद्वर्णनं विवेचनं च अग्रे क्रियते यथा अत्र निरूपितमेव कि ग्रहण विषये राहुकेतु राहुकृत ग्रहणम् असुरकृत ग्रहणस्य समाधानं भास्करेण यत् कृतं तत्र वस्तुतः किम् अस्ति कि यद्यपि राहुः कुमण्डलगो भवति राहुः राहु नामकः कश्चित् दैत्यविशेषः वस्तुतः राहु शब्दस्य असुर इति संज्ञा वर्तते तम इत्यपि संज्ञा वर्तते तो स राहु नामकः असुरः जदा भूच्छायायां विशति तदा चंद्रग्रहणे कारको भवति एवमेव सैव असुरः जदा चंद्रच्छायायां विशति तदा सूर्यग्रहणस्य कारको भवति इति पौराणिक आख्यानस्यापि अत्र संतोषजनकं समाधानं जायते अत्र केचन पारिभाषिक शब्दाः सन्ति यथा ग्रहणम् तो ग्रहणे किं भवति कश्चित् ग्राह्यः भवति कश्चित् ग्राहकः भवति तो ग्राह्य ग्राहकयोर् निष्पत्त्या तमसा आवृतत्वेन ग्रहणमिति कथ्यते गृह्णाति इति अत्र सूर्यस्य चन्द्रस्य वा ग्रहणं भवति अत्र भूभा नाम भूच्छाया भूभा कथ्यते भूच्छाया भूभा कथ्यते भूभा नाम छाया तो भूभा किमत्र भवति कि वस्तुतः भूगोलः परप्रकाशगोलोस्ति तो यदा भूगोलस्य एकस्मिन् भागे सूर्यमुखभागे प्रकाशः पतति तदा द्वितीय भागे सूर्याद् विरुद्ध दिशि भूच्छाया एव समग्रम् आच्छादयति अतः सूर्यस्य प्रकाशात् विरुद्ध दिशि या छाया उत्पद्यते सा भूगोलस्य गोलत्वात् सूच्याकारात् निस्सरति अग्रे सा भूभा चन्द्रकक्षामतीत्य बहिर्जाति इदमेव कारणं वर्तते कि यदा चन्द्रः भूभायां विशति तदा चन्द्रग्रहणं जायते प्रतिपूर्णिमान्ते न भवति चन्द्रग्रहणम् अत्र कारणं निरूपितमेव कि प्रायः पातासन्ने पातः पातासन्ने पाततुल्ये कियद्भागाधिकोनके अर्थात् मानैक्यार्धा दल्पे सरे चंद्रग्रहणं संभवति इति अत्र चंद्रग्रहणं किं भवति पूर्णिमायां भवति तत्र पूर्णिमायां किं भवति कि सूर्यात् षड्रास्यांतरेण चंद्रः तिष्ठति तो सूर्यात् षड्रास्यांतरेण तिष्ठति परंतु तत्र या चंद्रछाया समुत्पद्यते सूर्यात् विरुद्धदिशि सा छाया भूपृष्ठे समायाति अतएव सूर्यग्रहणं चंद्रग्रहणं यत्र पूर्णत्वेन दृश्यते तत्र सूर्यग्रहणं तु मेघवद् आच्छादन मात्रं भवति यथा मेघेन सूर्यः आच्छाद्यते तदा मेघाच्छादित प्रदेशे यथा सूर्यस्य दर्शनं न भवति तदवदेव सूर्यग्रहणेपि चंद्रस्य छायया सूर्यः मेघवद् आच्छाद्यते फलतः तस्मिन् भूभागे सूर्यस्य दर्शनं न भवति सूर्यस्य अदर्शनमेव ग्रहणमिति कथ्यते यद्यपि अदर्शनस्य अन्यान्यपि कारणानि सन्ति यदा क्षितिजाधस्थे अभवत् पृथिव्यां रात्रिः भवति तदापि सूर्यस्य दर्शनं न जायते तथा अन्येषां ग्रहाणामपि नक्षत्राणामपि यदा ते सूर्यस्य अतीव सन्निधौ भवन्ति तदापि सूर्यस्य प्रकाशैः तेषां प्रकाशकिरणाः अस्तङ्गताः भवन्ति लुप्ताः भवन्ति फलतः ते पृथिव्यां न दृश्यन्ते परन्तु अत्र कारणं तु भिन्नं क्षितिजात् ऊर्ध्वस्थेपि यदि इयम् स्थिति समायाति तदा सूर्यग्रहणं चन्द्रग्रहणं चोत्पद्यते सूर्यग्रहणे प्रायः अमान्ते भवति अत्र सूर्यग्रहणे अमान्ते भवति सूर्यग्रहणं सूर्यग्रहणे चन्द्रभाक्षादिका भवति अत्र यदि विचार्यते तर्हि खगोलीयपिण्डस्य दृश्यपथे यदि कस्यापि खगोलीयपिण्डस्य दृश्यपथे यदि द्वितीयखगोलीयपिण्डस्य व्यवधानं जायते तदा ज्योतिर्भिद्भिः ग्रहणमित्युच्यते एवं
द्विविधानि प्रथमे आच्छाद्य पिण्डः तथा छादक पिण्डश्च तब आच्छाद्य पिण्डः अतेव छाद्यः छादकश्चेति द्वौ भेदौ द्वौ पक्षौ समुत्पद्यते। चंद्रग्रहणे चंद्रः छाद्यः भूभाच्छादिका, सूर्यग्रहणे सूर्यश्छाद्यः चंद्रभाच्छादिका भवति। अत्र प्रकाशस्यापि नियमाः प्रयुज्यन्ते। वस्तुतः प्रकाशस्य सरलरेखायां गमनं भवति, अतेव प्रकाशस्य मार्गे यदि कश्चित् अवरोधक पदार्थो भवेत् तदा निश्चित रूपेण प्रकाशस्य अवरोधो भवति, ग्रहणेपि तद्वदेव जायते। प्रायः प्रकाशस्य किरणाः सदैव सरलरेखायां गच्छन्ति, अतेव तत्र अवरोधकत्वेन तत्र सूर्यग्रहणे चन्द्रः अवरोधको भवति तथा चन्द्रग्रहणे पृथ्वी अवरोधिका भवति, अतः तादृशी स्थिति समुत्पद्यते। इत्यनेन छाया समुत्पद्यते, प्रकाशात् विरुद्ध दिशे पदार्थस्यैव छाया निस्सरति, अतैव छाया रुत्पद्यते। अत्र वस्तुतः दीप्त वस्तुनः अत्र कारणं किम् अस्ति कि यथा सूर्यः स्वप्रकाशगोलः वर्तते तो सूर्यस्य स्वप्रकाशगोलकत्वात् तत्र छाया नोत्पद्यते, परंतु ये परप्रकाशग्रहाः उपग्रहाश्च सन्ति ते तो सूर्यप्रकाशेन दीप्ताः भवन्ति, अतैव सूर्यप्रकाशेन दीप्तत्वात् ते किं भवति छायाम् उत्पादयन्ति। चन्द्रगोलेपि तद्वदेव भवति, भूगोलेपि तद्वदेव भवति, भूभा समुत्पद्यते निस्सरति, चन्द्रकक्षाम् अतीत्य बहिर्जाति, चन्द्रभा समुत्पद्यते भूपृष्ठे समायाति, अतः तस्यां छायायां यदि कश्चित् भवति तदा सूर्यग्रहणं पश्यति। अतः दीप्तबिन्दु निःसृते अपसृत किरणपुञ्जे यदि कोऽपि पदार्थः अवरोधको भवेत् व्यवधान रूपेण आयाति, तर्हि पदार्थस्य छाया अपसृता असमिता असीमिता च भवति। एवमेव दीप्तपदार्थस्य श्रितकिरणपुञ्जे यदि कोऽपि पदार्थो व्यवधान रूपेण आयाति तर्हि तस्य पदार्थस्य द्वे छाये भवतः, प्रथमा अल्पा घनतरा द्वितीया दीर्घा विरलतया च। अतः दीप्तवस्तुनो लघुतरस्य पदार्थस्य छायापि द्विविधा भवति, अतः सौरमण्डले ग्रहाणाम् उपग्रहाणामपि छाया समुत्पद्यते, प्रत्येक ग्रहस्यापि छाया भवति प्रत्येक उपग्रहस्यापि छाया भवति, परन्तु सर्वेषां ग्रहणं भूपृष्ठान् न दृश्यते। यद्यपि संहितासु कुजादीनां ग्रहणस्यापि संकेतः प्राप्यते, परन्तु वस्तुतः चन्द्रछायया भूच्छायया वा तादृशं ग्रहणं नोत्पद्यते, परन्तु संहितायां विभिन्न ग्रहोपग्रहादीनां निर्धारणं तु अस्माकं खगोलशास्त्रे विद्यते, तदनुरोधेन तेषां कुजादीनामपि ग्रहणस्य संकेतः प्राप्यते। चन्द्रग्रहणस्य कारणं वस्तुतः भूगोलोपि ग्रहरूपेण विद्यते, भूगोलोपि ग्रहरूपेण विद्यते आधुनिक परिभाषया सूर्यकेन्द्रिक भ्रमणत्वात्। नक्षत्रकेन्द्रं प्रति यस्य भ्रमणं भवति नक्षत्रकेन्द्रं प्रति यस्य भ्रमणं भवति तस्य ग्रह इति संज्ञा, एवं ग्रहकेन्द्रिकं यस्य भ्रमणं भवति तस्य उपग्रह इति संज्ञा विद्यते। इत्यनेन सूर्यं परितः भ्राम्यमाणः किं भवति भूगोलादीनां गोलाकारत्वात् छाया सूच्याकारा भवति तथा चंद्रकक्षाम् अतीत्य बहु दूरं यावत् जाति, परन्तु सूर्यबिम्बे छाया नोत्पद्यते स्वप्रकाशपुञ्जत्वात्। एवमेव भूभा सूचि यदा चन्द्रः भूभा सूच्यां विशति तदा चन्द्रग्रहणं जायते, इति तु विधानमस्ति। एतेन विधानेन कदा ग्रहणं भविष्यति ग्रहणस्य सम्भावना निश्चीयते। माणिक्यार्धादल्पेसरे एतदर्थं विभिन्न उपकरणानि सन्ति, चन्द्रबिम्बानं सूर्यबिम्बानं सरप्रमाणं चन्द्रस्य गतिः सूर्यस्य गतिः भूभाप्रमाणम्, एतेषां सर्वेषाम् अवयवानां प्रथमतः गणितीय साधनं विधाय तदनन्तरं ग्रहणस्य साधनं क्रियते। तत्र द्विधा स्थितयो भवन्ति, एका यदा सर्वग्रहणं जायते तदा पञ्चधा स्थितयो भवन्ति, सम्मीरणं स्पर्शः मध्यग्रहणम् उन्मीरणं मोक्षश्च। खण्डग्रहणे किं भवति स्पर्शः मध्यग्रहणं मोक्षश्चेति। एवमेव ग्रह एतेषां सर्वेषाम् अवयवानां गणितेन साधनं
क्रियते। वस्तुतः भूगोलस्यापि ग्रहत्वं कल्पितं वर्तते। यद्यपि भारतीय मते आधार रूपेण द्यावा पृथ्वी माता देव अंतरिक्षो विष्णु पिता चेति प्रमाणेन भूगोलस्यापि उत्कृष्टत्वं मात्र रूपेण कल्पितं वर्तते, परंतु साक्षात् ग्रहत्वमस्य न कल्पितं। यद्वा भवतु, अत्र मतमतांतरमेव अस्ति, परंतु गणितीय दृष्ट्या गोली विधान दृष्ट्या वस्तुतः अंतरम नायाति। वस्तुतः प्रतिपूर्णिमान्ते ग्रहणं न दृश्यते। तत्र कारणं भवति कि छाया चंद्रपिंडात माने अजदा माने क्या रहा दर्प सर्व न भवति, तस्मिन् काले ग्रहण साधनं प्रयोजनहीनं भवति। कथमिति चतस्तु चंद्र भूभा मार्गे चंद्रः न विशति अपितु छाया भूभा इतस्ततः ऊर्ध्वभागात् अधःभागात् दक्षिणभागात् वामभागात् च निस्सरति, फलतः ग्रहणं नोत्पद्यते। वस्तुतः भूभा सर्वदा क्रांतिवृत्ते भ्रमति, परंतु चंद्रः विमण्डले भ्रमति। अस्य प्रायः कोणीयांतरं प्रायः पञ्च अंशाः नवकलाश्च विद्यन्ते। अतः चंद्रकक्षायां चंद्रो मासार्धे क्रांतिवृत्तम् उत्तरेण तथा मासार्धं यावत् क्रांतिवृत्तम् दक्षिणेन भ्रमति। अतः द्विवारं प्रतिमासं क्रांतिवृत्तम् अतिक्रामते। अस्य वर्णनं पूर्वाध्याये तु कृतमेव। अतः चंद्रग्रहणावसरे चंद्रो भूभायां प्रविशति, तदा भूभा च सर्वदा क्रांतिवृत्ते वर्तते। अतएव वस्तुतः सूर्योऽपि क्रांतिवृत्तं न जहाति, एवं भूभापि क्रांतिवृत्ते भ्रमति। अतः क्रांतिवृत्ते भ्रमणत्वात् चंद्रस्यापि क्रांतिवृत्ते उपस्थिति आवश्यकी। अतः चंद्रः क्रांतिवृत्ते स्थिते राहुकेतुर् भवति, अतएव चंद्रग्रहणं तदैव भवति यदा चंद्रो राहुकेतुः तिष्ठति। एवं चंद्रग्रहणं सदैव भवति तदा इयम् स्थिति नोत्पद्यते। छायायाः बहिर्गमनत्वात् एतादृशी स्थिति समुत्पद्यते। वस्तुतः चंद्रग्रहणेपि अनेके भेदाः सन्ति। वस्तुतः किं भवति, खंडग्रासग्रहणं सर्वग्रासः तथा खग्रासश्चेति, अत्र त्रिधा स्थितयो भवन्ति। एवमेव भूभाया किं भवति, प्रतिक्रमणं भूभायापि भवति। भूभापि चलति, भूभापि चलति, जलाचंद्रग्रहणं भवति। तदा चंद्रो भ्रमन् शनैः शनैः भूभायां उपछायायां विशति, एवं उपछायायां चंद्रालोको भूमित्वे भूमिरो भवति, परंतु समीपमागताः किरणाः पर्याप्तं चंद्रं प्रकाशयति। अतः चंद्रग्रहणस्य आभासादपि न विद्यते। ग्रहणं तदैव भवति जदा तदेव प्रतीयते जदा चंद्रः प्रच्छायायां प्रविशति। एवमेव छाया प्रच्छाया माध्यमेनापि ग्रहणस्य दृश्यत्वम् अदृश्यत्वं च, यतः छाया प्रच्छाया प्रमाणेनापि ग्रहणस्य दृश्यादृश्यत्वं निश्चीयते। भूभासाधनं गणितीयनियमेन क्रियते। अत्र गणितीयविधानं तावत् सरण्यां द्रष्टव्यं, तत्र गणितं कृतं वर्तते, तत्र द्रष्टव्यं। क्षेत्रमपि विद्यते कि केन रूपेण भूछाया भूभायाः आनयनं क्रियते। प्रायः भूभा साधनं चंद्रकक्षायामेव क्रियते। तत्र भास्करेण कमलाकरेण मुनीश्वरेणापि भूभा साधनं कृतं वर्तते, परन्तु मुनीश्वरस्य भूभा किं भवति, चंद्रकक्षास्पर्शकारिणी भवति। केवल कमलाकरी भूभा साधनं चंद्रकक्षान्तर्वर्तिनी भवति, अतएव कमलाकरीय भूभा साधनं सूक्ष्मं वर्तते। नवीन प्रकारेण भूभा साधनं सूक्ष्मत्वेन कृतं वर्तते। अत्र सूत्रात्मकं विधानम् अस्ति, तद्द्रष्टव्यं कि कथं सूर्यव्यासः चंद्रव्यासः भूव्यासः भूभाव्यासश्चेति सर्वेषां संकलनं विधाय केन रूपेण क्षेत्रोत्पत्तिर्जायते, द्रष्टव्यं तावत् क्षेत्रम्। अत्र अन्तःकोणद्वययोगः किं भवति, अत्र त्रिभुजेपि बहिः कोणयोर्योगो भवति, अन्तः बहिः कोणयोर्योगनिष्पत्त्या। अत्र यदि ल प्रमाणं तथा बी वन् प्रमाणं यदि साध्यते
तदा आधुनिक गणितेन भूभा व्यासानुरोधेन इदं सर्वं तु निश्चीयते। भूभा दैर्घ्यमपि साध्यते गत्यंतरानुपातेन। अत्र यदि भूभा दैर्घ्यम चित्रे भूओ अस्ति, भूओ अस्य मानमेव निश्चीयते। अतः अस्य मानम यदि अत्र समीकरणं भवति भूभा व्यासार्धं डिवाइडेड बाय भूभा दैर्घ्यम, तदेव तुल्यं भवति कस्य रेडियन विक्रात प्रमाणम तथा रेडियन प्रमाणम। अत्र भूभादैर्घ्यम, भूभादैर्घ्यम किं भवति, भूभा व्यासार्धम इनटू 20.6265 इत्यनेन भूभादैर्घ्यम निश्चीयते। अन्यत् सर्वं सरण्यां द्रष्टव्यम्। अत्र गणितीय विधानं विस्तृतं वर्तते, अतः केवलं संकेतितम्। सूर्यस्यापि ग्रहणं भवति, सूर्यस्य ग्रहणेपि भेदाः भवन्ति, यथा बलय ग्रहणं, बलयाकार ग्रहणं, कंकणाकृति ग्रहणं, खंडक ग्रहणं तथा सर्वग्रासः खग्रासश्चेति। अत्र पूर्णग्रहणं बलयाकार ग्रहणं च इति ग्रहणद्वयं महत्वपूर्णं वर्तते। बलयाकार ग्रहणं कथं भवति, कि वस्तुतः सूर्य बिंबात् चंद्र बिंबः किञ्चित् अल्पः वर्तते। तो यदि सूर्यः नीचासन्ने भवेत्, चंद्रः यदि उच्चासन्ने भवेत्, तरा कलात्मकं बिंबमानं सूर्यापेक्षा चंद्रस्य न्यूनं भवति। तस्याम स्थितौ यदा कियद् भागाधिकोणके इति प्रमाणेन पापासन्ने भवेत्, सूर्यात् षड्भान्तरेण चंद्रः यदि पापासन्ने भवेत्, तदा किं भवति, संपूर्ण बिंबस्य आच्छादनं न भवति, केवल मध्यभागे ही आच्छादनं भवति। अतः तत्र बलयाकृति ग्रहणं दृश्यते, कंकणाकृति ग्रहणमपि अस्य नामान्तरं विद्यते। एवमेव सर्वग्रास ग्रहणमपि भवति, सर्वग्रास ग्रहणे समग्र बिंबस्य आच्छादनं भवति। अत्रापि पञ्चधा स्थित्यो भवन्ति, सम्मीलनं स्पर्शः मध्यग्रहणं उन्मीलनं मोक्षश्च, एते पारिभाषिक शब्दाः सन्ति। स्पर्शः कदा भवति, यदा तस्य पाल्यो प्रथम योगः स्पर्शः, ग्राह्य ग्राहकयो प्रथम पाल्यो योगः स्पर्शः, अगरा केन्द्रं केन्द्रेण युनक्ति तदा मध्यग्रहणमिति। एवं यदा बहिः बहिस्थपाली यदा केन्द्रं विहाय अग्रे गच्छति तदा मोक्षारम्भ इति कथ्यते। एवं यदा समग्र बिंबं विहाय निर्गच्छति तदा मोक्ष इति कथ्यते। अतः अत्र सम्मीरति तर्हि सम्मीरणमिति, यदि निर्गच्छति तर्हि निर्मीरणमिति। अतः सम्मीरणं स्पर्शः, मध्यग्रहणं उन्मीरणं मोक्ष इति। प्रायः सूर्यग्रहणम् अमान्ते भवति, अमान्ते तिथ्यन्ते मध्यग्रहणं स्फुटमानेन। परन्तु अत्र किं भवति, कि सर्वदा स्फुट अमान्तस्य स्फुट पूर्णिमान्तस्य वा साधनं न क्रियते। अतः लम्बन नत्यादि संस्कारेण सूर्यग्रहणे स्फुट कालं विधाय तदनन्तरं ग्रहणादीनां साधनं क्रियते। लम्बन साधनं तत्र द्रष्टव्यं, के गर्भीय पृष्ठीय ग्रहयो पूर्वापरान्तरं लम्बनं भवति, एवं गर्भीय पृष्ठीय ग्रहयोः दक्षिणोत्तरं सरान्तरं नतिश्च कथ्यते। तन्नति लम्बनयोः संस्कारेण ग्रहणस्य स्फुटत्वं जायते, तथा परिलेख साधनेपि अस्य महदुपयोगो भवति। पूर्णग्रहणं किं भवति, प्रायः चन्द्रबिम्बव्यासः प्रायः यदा 33 कला 22 विकला तथा कला प्रमाणेन किं भवति, यदि 28 कला 48 विकला, अत्र किं भवति, अत्र कलादिकम् इतो दृश्यते। सूर्यबिम्बव्यासश्च 32 कला 36 विकला, अत्रापि प्रायः 31 कला 32 विकला पर्यन्तम् अस्य प्रमाणम् उपलभ्यते। अतः परमाधिकं बिम्बं परमाल्पबिम्बं, सूर्यस्यापि परमाधिकं बिम्बं परमाल्पबिम्बं। अतः चन्द्रबिम्बव्यासः सूर्यबिम्बव्यासात् कदाचित् अधिको भवति, कदाचित् समः, कदाचित् अल्पश्च। तो यदा सूर्यबिम्बव्यासात् चन्द्रबिम्बव्यासः अल्पः, तस्मिन् काले ही बलय ग्रहणस्य संभावना जायते। अतः पूर्णग्रहणे किं भवति, कि सूर्यस्य संपूर्ण बिम्बस्य आच्छादनं
चंद्रमे नाच्छादितो भवति, चंद्रः नीचे तिष्ठति, अतः एतादृशी स्थिति उत्पद्यते। वर्याकार ग्रहणे किं भवति, विपुल सूर्यबिम्ब मध्ये श्यामं वृत्ताकार चंद्रबिम्बं दृश्यते, तथा तदमित उज्ज्वल पूर्णं पूर्वबिम्बं भवति, अतः चंद्रे उच्चे तिष्ठति। एतादृशी स्थिति जरा जायते, चंद्रः उच्चे सूर्यः नीचे, तदा किं भवति, तदा वलयाकार ग्रहणम् उत्पद्यते। एवमेव खंडग्रहणं भवति कदा, माणिक्यार्धः दल्पे सरे तत्र यथा यथा तत्र अंतरं क्षीयते तथा तथा ग्रहणस्य आधिक्यं भवति। तो एवमेव मेघवद् आच्छादनं भवति सूर्यस्य। अत्र ग्रहणस्य स्थितिकाल विषयेपि विभेदाख्या विषयक तुलना, ग्रहणस्य स्थिति विषयक तुलना, ग्रहणस्य संभावना, तथा विभिन्न काले ग्रहणस्य स्वरूपं केन रूपेण कदा भविष्यति, एतत् सर्वं तु ग्राफ मध्ये विद्यते, तत्र द्रष्टव्यं। प्रायः राहु केतु विषये यः भ्रमः विद्यते, प्रायः भास्करी मतेन अस्य समाधानं भवति। सूर्य ग्रहणस्य संभावना तथा एकस्मिन् वर्षे ग्रहण संख्या विषये प्रायः सप्त ग्रहणम् उत्पद्यते। प्रायः दृश्यते कि यत् सूर्यस्य ग्रहण प्रमाणं शून्य अंशादारभ्य सार्ध अष्टादश अंश पर्यन्तं भुजांश प्रमाणेन सपात सूर्यस्य भुजांश प्रमाणेन ग्रहणं साधितं वर्तते। यद्यपि चंद्र विषये प्रायः पञ्चदश अंश पर्यन्तं अस्य प्रमाणं गृहीतं वर्तते। एतत् सर्वं द्रष्टव्यं। प्रायः राहुः पुनः प्रायः 46 माने 47.5 दिवसे पुनः प्राप्नोति, अतः अमावास्या पर्यन्तं प्रायः 14.75 दिनानि भवन्ति। एतन्मितं प्रमाणं भवति एकस्य पक्षस्य। अतः ग्रहण संख्या विषये प्रायः कस्मिन् वर्षे सप्त ग्रहणानि भवन्ति प्रायः इति, परन्तु सर्वाणि ग्रहणानि एकत्र एकस्मिन् भूभागे न दृश्यन्ते। ग्रहणानाम् आवृत्ति चक्रमपि पाश्चात्ये निर्मितं वर्तते कि कथं प्रथम ग्रहण चक्रं यदा पातानुरोधेन पूर्यते तदा द्वितीय चक्रस्य आरम्भो भवति। एतत् प्रमाणं प्रायः 18.5 वर्ष पर्यन्तं गृहीतं वर्तते। तदनन्तरं पुनः प्रत्यावर्तितो भवति। आच्छादनमपि जायते, परन्तु चंद्र ग्रहणं सूर्यग्रहणवन् न भवति। आच्छादनं भवति बुधकृत आच्छादनं, शुक्रकृत आच्छादनं, संक्रमणमिति कथ्यते। नक्षत्राणामपि आच्छादनं भवति। एतत् सर्वं तु अर्वाचीन ज्योतिर्विज्ञान प्रमाणेन बोध्यं। प्रायः बुध शुक्रयोः संक्रमणानि भवन्ति। कथं बुधस्य शुक्रस्य बिम्बं लघु वर्तते, तदा यदा शुक्रः बुधश्च यदा गच्छति तदा सूर्यबिम्बे कृष्णबिन्दोः सरणं दृश्यते, तदेव संक्रमणमिति कथ्यते। अत्र सारांशिकरूपेण कथ्यते यत् वस्तुतः ग्रहणस्य साधनं आकाशीय चमत्कारिक घटना रूपेण विद्यते। तत्र अमान्ते सरसत्ता स्वल्प सरसत्ता युक्त अमान्ते सूर्यग्रहणं, स्वल्प सरसत्ता युक्त पूर्णिमान्ते चंद्रग्रहणं संपद्यते। प्रायः अस्य प्रमाणं भास्करेणापि निरूपितं कि सपात सूर्यस्य भुजांशकाः यदा मनुनकाः चाद् ग्रहणस्य संभवः, परन्तु एतत् प्रमाणं अधुना किञ्चित् वर्हितं वर्तते। प्रायः सर्वग्रास ग्रहणं पापासन्ने भवति इत्यपि निश्चितमेव अस्ति। प्रायः सूर्यग्रहणं अमायां, चंद्रग्रहणं पूर्णिमायां, परन्तु प्रतिपूर्णिमान्ते चंद्रग्रहणं न, प्रति अमान्ते सूर्यग्रहणमपि न भवति। अतः सूर्यग्रहणे छाद्यः सूर्यः, छादकः चंद्रभा। चंद्रग्रहणे छाद्यः चंद्रः, छादिका भूभा इत्यादि प्रमाणं वर्तते। अत्र छाया संबंधी नियमा, प्रकाश संबंधी नियमा एतेपि प्रयुज्यन्ते, तथा अस्य भूभादीनाम् आनयनम्, स्थितिकालादीनां ज्ञानं, स्थितिकालः सर्वग्रहणकालः
ग्रहणस्य स्पर्शात् मोक्ष पर्यन्तं समग्र काल स्थिति काल इत्यादीनां साधनं गणितीय विधानेन बोध्यम् अधिकम् अत्र न कथयिष्यते। जयतु संस्कृतम्, जयतु भारतम्, जयतु ज्योति।